श्रीमद्वाल्मीकिरामायणं सुन्दरकाण्डं द्विषष्टितमः सर्गः तानुवाच हरिश्रेष्ठो हनुमान् वा अव्यग्रमनसो अव्यग्रमनसोऽयूयं मधुसेवतवानराः वानराः अहमावर्जिचि वर्जयिष्यामि युष्माकं परिपन्तिनः श्रुत्वा हनुमतो वाक्यं हरीनां प्रवरो गतः प्रवरोङ्गदः प्रत्युवाच प्रसन्नात्मा पिबन्तु हरयो मधु अवश्यं कृतकार्यस्य वाक्यं हनुमतो मया अकार्यमपि कर्तव्यं पुनरीदृशम् अङ्गदस्य मुखात् श्रुत्वा वचनं वानरर्षभाः साधु सा संहृष्टा वानराः प्रत्यपूजयन् पूजयित्वाङ्गदं सर्वे वानरा वानरर्षभं जग्मुर्मधुवनं नदीवेगैव द्रुमं ते प्रविष्टा मधुवनं पालानाक्रम्य शक्रितः शक्तितः अतिसर्गाश्च पटवो दृष्ट्वा श्रुत्वा च मैथिलीं पपुः सर्वे मधु तदा रस रसवत् उत्पत्य च ततः सर्वे वनपालान् समागतान् ते ते ताडयन्तशतशः सत्ता मधुवने तदा मधूनि द्रोणमात्राणि बाहुभिः परिगृह्यते पिबन्ति कपयः केचित् हृष्टवत् गणन्ति मे गणन्ति स्म संहिता सर्वे बक्षयन्ति तथा परे केचित पीत्वा पति वदिश्यन्ति मधुनि मधु मदू पिङ्गलाह मधुच्छे मधुचिष्ठेण कि केच्च जग्नुरन्य अन्योन्यमुत्कटाः अपरे वृक्षमूलेषु शाकागृह्य व्यवस्थिताः अत्यर्थं च मदग् मदग्लानाः अपर्णान्यास्तीर्य शी, शेरते उन्मत्तवेगा प्लवगा मधुमत्ताश्च हृष्टवत् क्षिपन्त्य क्षिपन्त्यपि तथा न्योन्यं सखलन्ति स्खलन्ति च तथा परे केचित् क्ष्वे श्वेडान् प्रकुर्वन्ति केचित् कूजन्ति हृष्टवन् हरयो मधुना मताः केचित् सुप्ता महीतले दृष्टा केचित् दसन्त्यर् अन्ये केचित् कुर्वन्ति चेतरत् कृत्वा केचित् वदन्ति अन्ये केचित् बुध्यन्ति चेतरत् ये मधुपाला स्युः प्रेष्यादधिमुखस्य

अ जानु बिरृष्टा देवमार्गं च दर्शिताः तदा ददिमुख क्रुद्दो वनप वनपस्तत्र वानरः हतं मधुवनं दृष्ट्वा सान्त्य सान्त्वयामासीन् एता गच्छत गच्छामो वानरानति दर्पितान् बलेनावर वारयिष्यामि प्रब् प्रभुञ्जानन् मधुतमं श्रुत्वा ददिमुखस्येदं वचनं वानरय वानरर्षभाः पुनर्वीरा मधुवनं तेनैव सहिता ययुः ये ेगेन सर्वे ते च प्लवङ्गमाः ते शिलापादपाश्चैव पाषाणानपि वानराः गृहीत्वा व्यागमन् क्रुद्धा यत्र ते कपि कुञ्जराः ते स्वामि वचनं वीरा हृदयेष्वस् सद्य तत् त्वरया ्याभ्य धावन्त साल सालताल शिलायुगा शिलायुधाः वृक्षसं वृक्षस्तांश लस्तांश वानरान् बलदर्पितान् अभ्यक्रामन् ततो वीरा बालास्तत्र सहस्रशः बलान् निवारयन्तश्च आसेदर् आसे दुर्हरयो हरीन् सन्दष्टोष्ट पुटा क्रुद्धा बत्स्यन्तो मुहुर्मुहुः अत दृष्टा दृष्ट्वा दधिमुखं क्रुद्धं वा नेगेन हनुमत्प्रमुखांस्तदा स्वक्षं सवृक्षं सवृक्षं तं महाबाहुम् आपतन्तं महाबलं वेगवन्तं विजग्राह बाहुभ्यां कुद मदांदो मदाधो न कृप चक्रे आर्यो मेति सह निष्पिप निष्पेशा निष्पेशाशु वेगेन वसुदातले सबग्न बाहुर बाहुरसुखो विहल शोणि शोणिक्षत शोणिक्षिता प्रमुमोह महवीरो मुहूर्त कपिकुंजर सह स संक्रुद्धो राजमातुलह वानरान् वारयामास दंडेन मधुपो मोहितान कथं चित्त विमुक्तस्तै वानरे वानरर्षभ उवाचै रका उवाचै का, कांतम कांतमागत्य अश्वान्वृत्यां समुपागतान गच्छत गच्छामो भर्ताम्नो यत्र वानरः सुग्रीवो विपुलग्रीवः सह रामेण तिष्ठति सर्वं चैवाङ्गते दोषं श्रावयिष्याम पार्थिवे अपर्षिं वचनं श्रुत्वा गातयिष्यति वानरान् इष्टं मधुवनं हेत सुग्रीवस्य महात्मनः पितृपैतामहं दिव्यं देवैरपि दुरासदं सवान सरानीमान सर्वान मधुलुपधान गतायुध इशह गाते इश्चति दंडे न सुग्रीवसम ससुह्रुजनान भद्वाहेते दुरातमानो रुपाग्न्यापरि पंतीना अपर अमर्ष प्रभवो रोषह सफलो में भविष्यति एवं काददिमुको वनपालन महाबलह जगामसह सोत पत्य वनपालय ही समन्वित ह निमेशन तरमात्रे न सहि प्राप्तो वनालय ह सहस्राम शुष्टो धीमान सुग्रीवो यत्र वानर ह रामम चलक्ष्मणं च ईव दृष्टवः सुग्रीवमेव च समप्रतिष्ठाम जगतीम काशनि पपातर ह से सनिपत्य महावीर ह सर्वैस्तय हरिदतिमुख पाल पाला परमेश्वर सदी नदनो भूवा कृवा शिसी चाजलि सुग्रीवशु तौ मूर्धना चरण प्रत्यपीडय इत्याशे श्रीमद् रामायणे वाल्मीकिये आदि काव्ये सुंदरकांडे द्विषष्टितमः सर्गः